Hare Krishna. We are learning Lakshmi Narasimha Karavalamba Stotram by Adi Shankaracharya. We have completed 9 verse. Today we will learn from the 10th verse. All of you repeat after me. Samsara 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 Bhikara Bhikara Karindra Karindra Kara Abhighata Kara Abhighata Nishpishta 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 Marma Marma Vapushaha Vapushaha Sakala Sakala Arti Arti Nasha Nasha Prana Prana Prayana Prayana Bhava Bhiti Bhava Samakulasya Samakulasya Lakshmi Narasimha Lakshmi Narasimha Mama Dehi Mama Dehi Karavalambam Karavalambam. Translation देखेंगे. I bow in reverence to you, O Lakshmi Narasimha. This worldly existence, like a huge and dreadful elephant, has struck me with its trunk, and crushed my vital strength. O Lord, destroyer of all suffering, I am overwhelmed by the fear of death and the cycle of life. O Lakshmi Narasimha, please save me by holding my hand. Let us learn line by line. Samsara Bhikara Karindra Kara Abhighata. Samsara Bhikara Karindra Kara Abhighata Nishpishta Marma Vapusha Sakalarti Nasha. Nishpishta Marma Vapusha Sakalarti Nasha. Prana Prayana Bhava Bhiti Samakulasya. Prana Prayana Bhava-bhiti Samakulasya. Lakshmi Narasimha Mama Dehi Karavalambam. Lakshmi Narasimha Mama Dehi Karavalambam. दो लाइन. संसार भीकर करींद्र कर अभिघात निष्पिष्ट मर्म वपुष सकलार्ति नाश. संसार भीकर करींद्र कर अभिघात निष्पिष्ट मर्म वपुष सकलार्ति नाश. प्राण प्रयाण भव भीति समाकुलस्य लक्ष्मी नरसिंहा मम देहि करावलंबम. प्राण प्रयाण भव भीति समाकुलस्य लक्ष्मी नरसिंहा मम देहि करावलंबम. पूरा श्लोक. संसार भीकर करींद्र कर अभिघात निष्पिष्ट मर्म वपुष सकलार्ति नाश प्राण प्रयाण भव भीति समाकुलस्य लक्ष्मी नरसिंहा मम देहि करावलंबम. संसार भीकर करींद्र कर अभिघात निष्पिष्ट मर्म वपुष सकलार्ति नाश प्राण प्रयाण भव भीति समाकुलस्य लक्ष्मी नरसिंहा मम देहि करावलंबम. Let us learn in the tune line by line. संसार भीकर करींद्र कर अभिघात. संसार भीकर करींद्र कर अभिघात. Though I have broken the word, you can say together also karabhighata. That is also correct. संसार भीकर करीन्द्र कर अभिघात। संसार भीकर करीन्द्र कर अभिघात। निष्पिष्ट मर्म वपुष सकलार्तिनाश। निष्पिष्ट मर्म वपुष सकलार्तिनाश। प्राण प्रयाण भव भीति समाकुलस्य। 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 लक्ष्मी नरसिंह मम देहि करावलम्बम्। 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 दो दो लाइन। संसार भीकर करीन्द्र कर अभिघात। निष्पिष्ट मर्म वपुष सकलार्तिनाश। संसार भीकर करीन्द्र कर अभिघात। निष्पिष्ट मर्म वपुष सकलार्तिनाश। संसार भीकर करीन्द्र कर अभिघात। निष्पिष्ट मर्म वपुष सकलार्तिनाश। संसार भीकर करीन्द्र कर अभिघात। निष्पिष्ट मर्म वपुष सकलार्तिनाश। प्राण प्रयाण भव भीति समाकुलस्य। लक्ष्मी नरसिंह मम देहि करावलम्बम्। प्राण प्रयाण भव भीति समाकुलस्य। लक्ष्मी नरसिंह मम देहि करावलम्बम्। प्राण प्रयाण भव भीति समाकुलस्य। लक्ष्मी नरसिंह मम देहि करावलम्बम्। प्राण प्रयाण भव भीति समाकुलस्य। लक्ष्मी नरसिंह मम देहि करावलम्बम्। पूरा श्लोक। संसार भीकर करीन्द्र कर अभिघात। निष्पिष्ट मर्म वपुष सकलार्तिनाश। प्राण प्रयाण भव भीति समाकुलस्य। लक्ष्मी नरसिंह मम देहि करावलम्बम्। संसार भीकर करीन्द्र कर अभिघात। निष्पिष्ट मर्म वपुष सकलार्तिनाश। प्राण प्रयाण भव भीति समाकुलस्य। लक्ष्मी नरसिंह मम देहि करावलम्बम्। संसार भीकर करीन्द्र कर अभिघात। निष्पिष्ट मर्म वपुष सकलार्तिनाश। प्राण प्रयाण भव भीति समाकुलस्य। लक्ष्मी नरसिंह मम देहि करावलम्बम्। संसार भीकर करीन्द्र कर अभिघात। निष्पिष्ट मर्म वपुष सकलार्तिनाश। प्राण प्रयाण भव भीति समाकुलस्य। लक्ष्मी नरसिंह मम देहि करावलम्बम्। Verse number 11. अंधस्य मे हृत हृत विवेक विवेक महा महा धनस्य धनस्य चोरैः चोरैः प्रभो प्रभो बलिभिः बलिभिः इन्द्रियाणाम् इन्द्रियाणाम् अधेयैः अधेयैः मोह मोह अंध अंध कूप कूप कुहरे कुहरे विनिपातितस्य विनिपातितस्य लक्ष्मी नरसिंह लक्ष्मी नरसिंह मम देहि मम देहि करावलंबम। करावलंबम। Translation: O Lord, I have become blind and my great wealth of wisdom and discrimination has been stolen by the powerful thieves in the form of my senses. I have fallen into the dark and blinding well of delusion. O Lakshmi Narasimha, please save me by holding my hand. Let us learn line by line. Andhasya me hruta viveka mahadhanasya. अन्धस्य मे हृत विवेक महाधनस्य चोरै प्रभो बलिभिर् इन्द्रियाणाम् अधेयैः चोरै प्रभो बलिभिर्इन्द्रियाणामधेयैः मोहान्धकूपकुहरे विनिपातितस्य मोहान्धकूपकुहरे विनिपातितस्य लक्ष्मी नरसिंह मम देहि करावलंबम। लक्ष्मी नरसिंह मम देहि करावलंबम। दो दो लाइन। अंधस्य मे हृत विवेक महाधनस्य चोरै प्रभो बलिभिर् इन्द्रियाणाम् अधेयैः। अन्धस्य मे हृत विवेक महाधनस्य चोरैः प्रभो बलिभिर्इन्द्रियाणाम् अधेयैः मोहान्धकूपकुहरे विनिपातितस्य लक्ष्मी नरसिंह मम देहि करावलंबम्। मोहान्धकूपकुहरे विनिपातितस्य लक्ष्मी नरसिंह मम देहि करावलंबम्। पूरा श्लोक। अंधस्य मे हृत विवेक महाधनस्य चोरै प्रभो बलिभिर् इन्द्रियाणाम् अधेयैः मोहान्धकूपकुहरे विनिपातितस्य लक्ष्मी नरसिंह मम देहि करावलंबम्। अन्धस्य मे हृत विवेक महाधनस्य चोरै प्रभो बलिभिर्इन्द्रियाणाम् अधेयैः मोहान्धकूपकुहरे विनिपातितस्य लक्ष्मी नरसिंह मम देहि करावलंबम्। Let us learn in the tune line by line. Andhasya me hruta viveka mahadhanasya. अन्धस्य मे हृत विवेक महाधनस्य। अन्धस्य मे हृत विवेक महाधनस्य। अन्धस्य मे हृत विवेक महाधनस्य। चोरै प्रभो बलिभिरिन्द्रियाणाम् अधेयैः। चोरै प्रभो बलिभिरिन्द्रियाणाम् अधेयैः। चोरैः प्रभो बलिभिरिन्द्रियाणाम् अधेयैः। चोरैः प्रभो बलिभिरिन्द्रियाणाम् अधेयैः। मोहान्धकूपकुहरे विनिपातितस्य। मोहान्धकूपकुहरे विनिपातितस्य। मोहान्धकूपकुहरे विनिपातितस्य। मोहान्धकूपकुहरे विनिपातितस्य। लक्ष्मी नरसिंहा मम देहि करावलम्बम्। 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 दो दो पार्ट। मम देहि करावलम्बम्। अन्धस्य मे हृत विवेक महाधनस्य चोरैः प्रभो बलिभिरिन्द्रियाणाम् अधेयैः। अन्धस्य मे विवेकमहाधनस्य चोरैः प्रभो बलिभिरिन्द्रियाणाम् अधेयैः। अन्धस्य मे हृत विवेक महाधनस्य चोरैः प्रभो बलिभिरिन्द्रियाणाम् अधेयैः। अन्धस्य मे हृत विवेकमहाधनस्य चोरैः प्रभो प्रभो बलिभिरिन्द्रियाणाम् अधेयैः। मोहान्धकूपकुहरे विनिपातितस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। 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 पूरा श्लोक। अन्धस्य मे हृत विवेक महाधनस्य चोरैः प्रभो बलिभिरिन्द्रियाणाम् अधेयैः। मोहान्धकूपकुहरे विनिपातितस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। अन्धस्य मे चोरैः प्रभो बलिभिरिन्द्रियाणाम् मोहान्धकूपकुहरे विनिपातितस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। अन्धस्य मे हृत विवेक महाधनस्य चोरैः प्रभो बलिभिरिन्द्रियाणाम् अधेयैः। मोहान्धकूपकुहरे विनिपातितस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। मोहान्धकूपकुहरे विनिपातितस्य चोरैः प्रभो बलिभिरिन्द्रियाणाम् विनिपातितस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। पूरा श्लोक दो बार हो गया। Yes Prabhu ji. Next shloka 12 number. Lakshmipate Lakshmipate Kamalnabha Kamalnabha Suresh Suresh Vishnu Vishnu Vaikuntha Vaikuntha Krishna Krishna Madhusudana Madhusudana Pushkaraksha Pushkaraksha Brahmanya Brahmanya Keshava Keshava Janardhana Janardhana Vasudeva Vasudeva Devesha Devesha దేహి దేహి కృపణాస్య కృపణాస్య కరావలంబం. కరావలంబం. Translation. O Lord of Lakshmi, lotus naveled one, Lord of the gods, O Vishnu, O Vaikuntha, Krishna, Madhusudana, lotus-eyed Lord, O protector of Dharma, Keshava, Janardana, Vasudeva, O Lord of all, to this helpless one, please save by holding my hand. Let us learn line by line. Lakshmi Pate Kamalanabha Suresha Vishnu. Lakshmipate Kamalanabha Vishnu. ये 12 के सामने 9th verse Prabhu ji. Yes वो करेक्शन होना है टोटली। वैकुंठ कृष्ण मधुसूदन पुष्कराक्ष Vaikuntha Krishna Madhusudana Pushkaraksha Brahmanya Keshava Janardhana Vasudeva Brahmanya Keshava Janardhana Vasudeva Devesha దేహి కృపణస్య కరావలంబం. దేవేశ కృపణస్య కరావలంబం. दो दो लाइन। लक्ष्मीपते कमलनाभ सुरेश विष्णु वैकुंठ कृष्ण मधुसूदन पुष्कराक्ष Lakshmipate Kamalanabha Suresha Vishnu Vaikuntha Krishna Madhusudana Pushkaraksha Brahmanya Keshava Janardhana Vasudeva Devesha देहि कृपणस्य करावलंबम। Brahmanya Keshava Janardhana Vasudeva Devesha దేహి కృపణస్య కరావలంబం. पूरा श्लोक। लक्ष्मीपते कमलनाभ सुरेश विष्णु वैकुंठ कृष्ण मधुसूदन पुष्कराक्ष ब्रह्मण्य केशव जनार्दन वासुदेव देवेश देहि कृपणस्य करावलंबम। Lakshmipate Kamalanabha Suresha Vishnu Vaikuntha Krishna Madhusudana Pushkaraksha Brahmanya Keshava Janardhana Vasudeva Devesha దేహి కృపణస్య కరావలంబం. One more time. Lakshmipate Kamalanabha Suresha Vishnu Vaikuntha Krishna Madhusudana Pushkaraksha Brahmanya Keshava Janardhana Vasudeva Devesha దేహి కృపణస్య కరావలంబం. Lakshmipate Kamalanabha Suresha Vishnu Vaikuntha Krishna Madhusudana Pushkaraksha Brahmanya Keshava Janardhana Vasudeva Devesha దేహి కృపణస్య కరావలంబం. Translation. O Lord of Lakshmi, lotus naveled one, Lord of the gods, O Vishnu, O Vaikuntha, Krishna, Madhusudana, lotus-eyed Lord, O protector of Dharma, Keshava, Janardana, Vasudeva, O Lord of all, to this helpless one, please save me by holding my hand. Let us learn line by line in the tune. Lakshmi Pate Kamalanabha Suresha Vishnu. Lakshmipate Kamalanatha Suresha Vishnu. Lakshmi Pate Kamalanabha Suresha Vishnu. Lakshmipate Kamalanabha Suresha Vishnu. Vaikuntha Krishna Madhusudana Pushkaraksha. Vaikuntha Krishna Madhusudana Pushkaraksha. Vaikuntha Krishna Madhusudana Pushkaraksha. Vaikuntha Krishna Madhusudana Pushkaraksha. Brahmanya Keshava Janardana Vasudeva. Brahmanya Keshava Janardana Vasudeva. Brahmanya Keshava Janardana Vasudeva. Brahmanya Keshava Janardana Vasudeva. Devesha Dehi Kripanasya Karavalambam. Devesha Dehi Kripanasya Karavalambam. Devesha Dehi Kripanasya Karavalambam. Devesha Dehi Kripanasya Karavalambam. I took Kripanasya in the first part. You can take it in the second part also. This way also you can chant. Devesha Dehi Kripanasya Karavalambam. Devesha Dehi Kripanasya Karavalambam. Do line. Lakshmi Pate Kamalanabha Suresha Vishnu. Vaikuntha Krishna Madhusudana Pushkaraksha. Lakshmi Pate Kamalanabha Suresha Vishnu. Vaikuntha Krishna Madhusudana Pushkaraksha. Lakshmi Pate Kamalanabha Suresha Vishnu. Vaikuntha Krishna Madhusudana Pushkaraksha. Lakshmi Pate Kamalanabha Suresha Vishnu. Vaikuntha Krishna Madhusudana Pushkaraksha. Brahmanya Keshava Janardana Vasudeva. Devesha Dehi Kripanasya Karavalambam. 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 Pura shlok. Lakshmi Pate Kamalanabha Suresha Vishnu. Vaikuntha Krishna Madhusudana Pushkaraksha. Brahmanya Keshava Janardana Vasudeva. Devesha Dehi Kripanasya Karavalambam. Lakshmi Pate Kamalanabha Suresha Vishnu. Vaikuntha Krishna Madhusudana Pushkaraksha. Brahmanya Keshava Janardana Vasudeva. Devesha Dehi Kripanasya Karavalambam. One more time. Lakshmi Pate Kamalanabha Suresha Vishnu. Vaikuntha Krishna Madhusudana Pushkaraksha. Brahmanya Keshava Janardana Vasudeva. देवेश देहि कृपणस्य करावलम्बम्। लक्ष्मीपते कमलनाभ सुरेश विष्णु वैकुण्ठ कृष्ण मधुसूदन पुष्कराक्ष ब्राह्मण्य केशव जनार्दन वासुदेव देवेश देहि कृपणस्य करावलम्बम्। Shloka number 13. Yat Mayaya यत् मायया ऊर्जित वपुः प्रचुर प्रवाह मग्न अर्थम अत्र निवहे ऊरु लक्ष्मी नरसिंह चरण अब्ज। I think इसमें ऊरु करावलंबम ऐसा एक है, सॉरी बीच में एक लाइन रह गया। I will start from मग्न। मग्न अर्थ अत्र, I am sorry, अत्र निवहे ऊरु कर अवलंबम लक्ष्मी नरसिंह चरण अब्ज लक्ष्मी नरसिंह चरण अब्ज मधुव्रतेन स्तोत्रं कृतं सुखकरं भुवि शंकरेण। ट्रांसलेशन देखेंगे। I bow in reverence to Lakshmi Narasimha for the sake of those who are drowned in the powerful current of worldly existence caused by his Maya. This hymn, seeking the great support of his hand, has been composed by Shankara, who is deeply devoted to the nectar of the lotus feet of Lakshmi Narasimha. This stotram brings happiness in this world. So let us learn line by line. Yan mayayorjita vapu prachura pravaha. Yan mayayorjita vapu prachura pravaha. One more time. Yan mayayorjita vapu prachura pravaha. Yan mayayorjita vapu prachura pravaha. Magnarthamatra nivaheru karavalambam. Magnarthamatra nivaheru karavalambam. निवहेरु, हे को elongate करना है। Okay. Lakshmi Narasimha चरणाब्ज मधुव्रतेन लक्ष्मी नरसिंह चरणाम्बुज मधुव्रतेन। चरणाम्बुज नहीं है, चरणाब्ज। ओके। लक्ष्मी नरसिंह चरणाब्ज मधुव्रतेन। लक्ष्मी नरसिंह चरणाब्ज मधुव्रतेन। स्तोत्रं कृतं सुखकरं भुवि शंकरेण। स्तोत्रं कृतं सुखकरं भुवि शंकरेण। दो दो लाइन। यन्माययोर्जित वपु प्रचुर प्रवाह मग्नार्थम अत्र निवहेरु करावलंबम। यन्माययोर्जित वपुः प्रचुर प्रवाह मग्नार्थम अत्र निबहेडु करावलम्बम। अवलम्बम्। लक्ष्मी नरसिंह चरणाब्ज मधुव्रतेन स्तोत्रं कृतं सुखकरं भुवि शंकरेण। लक्ष्मी नरसिंह चरणाब्ज मधुव्रतेन स्तोत्रं कृतं सुखकरं भुवि शंकरेण। पूरा श्लोक। यन्माययोर्जित वपु प्रचुर पवाह भग्नार्थमत्र निवहेरु करावलम्बं लक्ष्मी नरसिंह चरणाब्ज मधुव्रतेन स्तोत्रं कृतं सुखकरं भुवि शंकरेण। यन्माययोर्जित वपुः प्रचुर प्रवाह मग्नार्थम अत्र निबहोहेरु करावलम्बं लक्ष्मी नरसिंह चरणाब्ज मधुव्रतेन स्तोत्रं कृतं सुखकरं भुवि शंकरेण। लाइन बाय लाइन सीखेंगे। यन्माययोर्जित वपुः प्रचुर प्रवाह यन्माययोर्जित वपुः प्रवाह यन्माययोर्जित वपुः प्रचुर प्रवाह मग्नार्थमत्र निवहेरु करावलम्बम् मग्नार्थमत्र निवहेरु करावलम्बम् लक्ष्मी नरसिंह चरणाब्ज मधुव्रतेन लक्ष्मी नरसिंह चरणाब्ज मधुव्रतेन लक्ष्मी नरसिंह चरणाब्ज मधुव्रतेन लक्ष्मी नरसिंह चरणाब्ज मधुव्रतेन स्तोत्रं कृतं सुखकरं भुवि शंकरेण। स्तोत्रं कृतं सुखकरं भुवि शंकरेण। In all previous verse we stopped after Lakshmi Narasimha in the fourth line. Therefore I am stopping Stotram Kritam. Stotram Kritam Sukhakaram Bhuvi Shankarena. स्तोत्रं कृतं सुखकरं भुवि शंकरेण। दो लाइन। यन्माययोर्जित वपु प्रचुर प्रवाह मग्नार्थमत्र निवहेरु करावलम्बम्। यन्माययोर्जित वपुः प्रचुर प्रवाह मग्नार्थमत्र निवहेरु करावलम्बम्। यन्माययोर्जित वपु प्रचुर प्रवाह मग्नार्थमत्र निवहेरु करावलम्बम्। यन्माययोर्जित वपुः प्रचुर प्रवाह मग्नार्थमत्र निवहेरु करावलम्बम्। लक्ष्मी नरसिंह चरणाब्ज मधुव्रतेन स्तोत्रं कृतं सुखकरं भुवि शंकरेण। लक्ष्मी नरसिंह चरणाब्ज मधुव्रतेन स्तोत्रं कृतं सुखकरं भुवि शंकरेण। लक्ष्मी नरसिंह चरणाब्ज मधुव्रतेन स्तोत्रं कृतं सुखकरं भुवि शंकरेण। लक्ष्मी नरसिंह चरणाब्ज मधुव्रतेन। स्तोत्रं कृतं सुखकरं भुवि शङ्करेण। पूरा श्लोक। यन्माययोर्जितवपुः प्रचुरप्रवाह मग्नार्थमत्र निवहेरुकरावलम्बं लक्ष्मी नरसिंह चरणाब्जमधुव्रतेन स्तोत्रं कृतं सुखकरं भुवि शङ्करेण। यन्माययोर्जितवपुः प्रचुरप्रवाह मग्नार्थमत्र निवहोरुकरावलम्बं लक्ष्मी नरसिंह चरणाब्जमधुव्रतेन स्तोत्रं सुखकरं भुवि शङ्करेण। One more time. यन्माययोर्जितवपुः प्रचुरप्रवाह मग्नार्थमत्र निवहेरुकरावलम्बं लक्ष्मी नरसिंह चरणाब्जमधुव्रतेन स्तोत्रं कृतं सुखकरं भुवि शङ्करेण। यन्माययोर्जितवपुः प्रचुरप्रवाह मग्नार्थमत्र लक्ष्मी नरसिंह चरणाब्जमधुव्रतेन स्तोत्रं कृतं सुखकरं भुवि शङ्करेण। इति श्री लक्ष्मी नरसिंह करावलम्ब स्तोत्रं सम्पूर्णम्। इति आज का श्लोक एक बार पारायण होगा मेरे से 10 नंबर से, श्रोत्रा 10 to 13। माता जी, हाँ अभी ठीक है, 10 नंबर। संसार भीकर करीन्द्र कर अभिघात, बहुत छोटा हो गया। हरे कृष्णा। You can see, Prabhuji? I can see, but the letters are too small. हाँ, अभी थोड़ा बड़ा हो गया। Yes, अभी don't change it. Let it be like that. I'm restarting 10th verse. संसार भीकर करीन्द्र कर अभिघात निष्पिष्ट मर्म वपुष सकलार्तिनाश प्राण प्रयाण भव भीति समाकुलस्य लक्ष्मी नरसिंह मम देहि करावलम्बम्। Verse number 11. अंधस्य मे हृत विवेक महाधनस्य चोरै प्रभो बलिभिरिन्द्रियाणाम् अधेयैः मोहान्धकूपकुहरे विनिपातितस्य लक्ष्मी नरसिंह मम देहि करावलम्बम्। Verse number 12. Lakshmipate Kamalnabha Suresh Vishnu Vaikuntha Krishna Madhusudan Pushkaraksha ब्रह्मण्य केशव जनार्दन वासुदेव देवेश देहि कृपणस्य करावलम्बम्। Verse number 13. यन्माययोर्जितवपुः प्रचुरप्रवाह मग्नार्थमत्र निवहेरुकरावलम्बं लक्ष्मी नरसिंह चरणाब्जमधुव्रतेन स्तोत्रं कृतं सुखकरं भुवि शङ्करेण। इति श्री लक्ष्मी नरसिंह करावलम्ब स्तोत्रं सम्पूर्णम्. All of you repeat after me. Hare Krishna, Krishna Krishna, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Rama Rama, Hare Hare. Hare Rama, Rama Rama, Hare Hare. Hare.